नमस्सभायै सभागृहे उपस्थिताः सर्वे संस्कृतसेवकाः साधकाः सर्वे पूजनीयाः। अत्र आगमनात् पूर्वम् आगमनानन्तरं च या प्रतिपुष्टिः मया प्राप्ता तस्य आधारेण विषयस्य प्रतिपादनं करिष्यामि। सामान्यतः किमर्थं संस्कृतं पठनीयं प्रश्नः भवति। केचन संस्कृतं इच्छन्ति किन्तु संस्कृत भारत्याः कार्यं कर्तुं न इच्छन्ति, अतः स्वपठनाय आगच्छन्ति इति एका समस्या मया श्रुता अवलोकिता च। अस्माभिः अपि ज्ञातव्यम् एषः प्रपञ्चः किमर्थं रचितः इति। तो संस्कृत भारत्याः किमपि नूतनं कार्यम् आरब्धम् इति नास्ति। वयं सर्वे हिन्दवः अस्माकं पूर्वजैः एव अस्माकं पुरतः एकं लक्ष्यं स्थापितम् आसीत्। तत्तु प्राचीनकालतः, न तु अर्वाचीनकाले। तद् लक्ष्यं वयं जानीमः किन्तु विस्मरामः। कृण्वन्तो विश्वमार्यम् इति लक्ष्यम्। संपूर्ण विश्वे ये केऽपि निवसन्ति ते सर्वे आर्याः भवन्तु। आर्यः इति जातिवाचकः शब्दः नास्ति, गुणवाचकः शब्दः अस्ति। अतः आर्याः भवन्तु एतस्य अर्थः सुसंस्कृताः भवन्तु इति एव। विश्वे यदि शान्तिः आवश्यकी, सुखं समाधानम् उन्नतजीवनम् आवश्यकं, तर्हि अस्माभिः परिश्रमः करणीयः एव। अनायासेन सर्वं न शक्यते। अस्माकं पूर्वजैः कदा प्रयत्नः आरब्धः एतत् लक्ष्यं स्वीकृत्य तु उपचतुस्सहस्रवर्षाणि जातानि। 4322 सहस्रवर्षपूर्वतः आरम्भः जातः इति इतिहासे लिखितमस्ति। तैः किं कृतं? तु भारतदेशतः विदेशं प्रति यात्रा कृता। अन्यदेशानां विषये तु विवरणं न वदिष्यामि, किन्तु अमेरिकादेशं ते प्राप्ताः। तु उपसार्धैकसहस्रवर्षपूर्वं नौकाद्वारा पद्भ्यां च अस्माकं पूर्वजाः अमेरिकां प्राप्ताः। पोलिनेशिया इति उपसहस्रद्वीपानां कश्चन समूहः न्यूजीलैण्ड् समीपे अस्ति। ततः तैः नौकाद्वारा प्रयाणं कृतम्। अमेरिकादेशस्य पश्चिमतटे ते प्राप्ताः। पद्भ्यामपि प्राप्ताः। मध्ये सागरः अस्ति, कथं वा ते पद्भ्यां गन्तुं शक्नुवन्ति? अहमपि आश्चर्यचकितः जातः। अनन्तरं मानचित्रं स्वीकृत्य अहम् उपविष्टवान्। तदा विवरणे सह मानचित्रस्य तुलनां कृतवान्। तदा ज्ञातं कथं ते गताः। तो आदौ ते उत्तरदिशि प्रयाणं कृतवन्तः। साइबेरिया पर्यन्तं गताः। रशिया इति राज्ये साइबेरिया कश्चन प्रान्तः।
तत्र साम्प्रतमपि 36 बौद्धमठाः सन्ति। लेखकेन लिखितं यदा अहं तत्र गतवान् तदा मम स्वागतं मधुपर्केण जातम्। अतः भारतीयपरम्पराः स्वागतस्य वर्तमानकाले अपि जीवति। मठं प्रविष्टवान् लेखकः तदा पुरतः एकं सुन्दरं सरस्वती चित्रं प्राप्तवान्। तो सैबेरिया प्रान्तस्य समीपे अलास्का प्रान्तः अपि अस्ति। भवन्तः यदि मानचित्रं पश्यन्ति मध्ये केवलं 100 मैल् समुद्रः अस्ति। उत्तरध्रुवसमीपे अस्ति। अतः अधिककालं यावत् सागरस्य जलं हिमवत् भवति। अतः हिमस्य उपरि चलितुं शक्यते। ततः अस्माकं पूर्वजाः अलास्का प्रान्तं प्राप्य ततः अमेरिकां प्राप्तवन्तः। अमेरिकादेशे तैः किं कृतं? तो डॉक्टर वाकणकर इति कश्चन प्राध्यापकः उज्जैन्यां विश्वविद्यालये पाठयति स्म। सः इतिहास पुनः पुरातत्वस्य निष्णातः। तेनैव मध्यप्रदेशे भीमबेटका इति काचित् गुफा वर्तते। तत्र बहु कतिपयलक्षवर्षपूर्वं चित्राणि चित्रितानि आसन्। तेषाम् अन्वेषणं कृतम्। अतः सः जगप्रसिद्धः जातः। अमेरिकादेशे काचित् संगोष्ठी आसीत्। तत्र तस्य आवाहनम् आसीत्। तेन उक्तम् अहम् आगमिष्यामि, किन्तु मम कंडीशन् अस्ति। तत्र ये मूल अमेरिकन् जनाः सन्ति तैः सह मेलितुम् इच्छामि। ते आयोजकाः मान्यं कृतवन्तः। अतः एषः प्राप्तवान्। संगोष्ठ्याः अनन्तरं रेड इंडियंस यत्र निवसन्ति तत्र मेलितुं गतवान्। तस्य मुखादेव मया सर्वं विवरणं श्रुतमस्ति। तत्र प्राप्य यदा प्रथमः व्यक्तिः प्राप्तः तस्मिन् ग्रामे, तेन सह तस्य परिचयः जातः। स्वस्य नाम तेन उक्तम्। एतेन तस्य पुनरावृत्तिः कृता। सः आश्चर्यचकितः। तेन उक्तम् एतावत् पर्यन्तं केनापि, इत्युक्ते वैदेशिकेन, मम नामोच्चारणं स्पष्टरीत्या न उच्चारितं। भवान् प्रथमः स्पष्टतया मम नामोल्लेखं कृतवान्। तदा डॉक्टर वाकणकर हसितवान्। सः उक्तवान् भवतः नाम तु संस्कृते अस्ति। अहं संस्कृतं जानामि, अतः उच्चारणं शुद्धं कर्तुं शक्नोमि। रेड इंडियन जनानां नामानि कथं संस्कृते सन्ति? अनन्तरं सः आग्रहं कृतवान् भवतः गृहं दर्शयतु। तदा सः उक्तवान् न न न, वैदेशिकानां प्रवेशः नास्ति। किमर्थम् इत्युक्ते बहूनि आक्रमणानि अस्माकम् उपरि जातानि, अतः एते विश्वासार्हाः न सन्ति। किन्तु ग्रामे ये वृद्धाः, तैः सह तेन वार्ता कृता। अहम् इण्डियातः आगतवान् अस्मि, भवन्तः अपि रेड इंडियन्स् सन्ति, आवयोः मध्ये भेदः नास्ति इत्यादि बहु तर्कम् उपस्थापितवान्। तदा अनुमतिः प्राप्ता। सः गृहं प्रविश्य पृष्टवान् भवन्तः पूजां कथं कुर्वन्ति दर्शयन्तु। तदा एकः प्रकोष्ठः उद्घाटितः। तत्र अग्निः प्रज्वलति स्म। एषः उक्तवान् भवन्तः पूजां कृत्वा दर्शयन्तु।
तदा ते अग्निं परितः उपविश्य किमपि उच्चारणम् आरब्धवन्तः। के किं वदन्ति स्म इति तस्य अवगमनं न जातं, किन्तु अन्ते मन्त्रसदृशं किमपि उक्त्वा हुआ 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 इति ते नादं कृतवन्तः। तदा एतेन जातम् एते स्वाहा स्वाहा इति वदन्तः सन्ति। ते उक्त्वा किमपि अग्नेः समर्पयन्ति स्म। अतः एतेन जातम् एते यज्ञं कुर्वन्ति, एते अग्निपूजिकाः। वेदे यथा आग्रहः अस्ति यज्ञं कुर्वन्तु, तथा ते इदानीमपि कुर्वन्ति। एषा घटना केवलम् अमेरिकादेशस्य नास्ति। दक्षिणं गत्वा मेक्सिको, मय संस्कृति, होण्डरस्, इन्का संस्कृति, अनन्तरं पेरू, एतावत्पर्यन्तम् इदानीमपि भारतीयसंस्कृतेः प्रभावः सर्वत्र दृश्यते। भाषासु, व्यवहारेषु। यथा पेरुदेशस्य अन्तिमः राजा, यः तस्य उपरि स्पेनिश् जनैः आक्रमणं कृतं, सः युद्धे मृतः। तस्य 4 पत्न्यः आसन्। ताः सर्वाः सतीं गतवत्यः। तेषां परम्परा तथा आगता। पुनः इदानीमपि तेषां पञ्चाङ्गे अधिकमासः अस्ति। तु कालगणना अपि अस्माकम् अस्ति। तु तादृशाः बहवः अंशाः इदानीमपि दृश्यन्ते। एतत् सर्वं कर्तुं कियान् परिश्रमः तैः कृतः। भारततः निर्गत्य एतावत् दूरम् आगत्य भाषापाठनं, ग्रन्थानां नयनं, तत्पाठनं, रामायणस्य विश्वे सर्वत्र सञ्चारः अस्ति। एतत् कथं साधितं, किमर्थं साधितं? तो एकमेव लक्ष्यमासीत्, कृण्वन्तो विश्वमानि। तैः तु राज्यं कुत्रापि न स्थापितं स्वस्य, केवलं भारतीयसंस्कृतेः प्रचारः कृतः। लक्ष्यं सम्पूर्णविश्वस्य कल्याणमिति एव आसीत्। यदि सर्वं विश्वं सुसंस्कृतं भविष्यति तर्हि परिणामवशात् सर्वे सुखिनः भविष्यन्ति। अस्माकं घोषणा अपि अस्ति, सर्वे सुखिनः भवन्तु इति। तत् साधयितुमेव एते प्रयत्नाः तैः कृताः। तेषां जीवनकाले किञ्चित् तैः साधितं, किन्तु अग्रे भारतीयाः दुर्बलाः जाताः इति कारणेन विदेशगमनमेव तैः स्थगितं। यः कोऽपि विदेशं गच्छति स्म समुद्रं उत्तीर्य, तस्य उपरि बहिष्कारः इति स्थितिः आगता। इदानीं पुनः कालः परिवर्तितः अस्ति। तद् लक्ष्यं साधयितुं पुनः प्रयत्नः अस्माभिः करणीयः अस्ति। लक्ष्यं संस्कृतभारतीद्वारा स्थापितं नास्ति, अस्माकं पूर्वजैः एव आदेशः कृतः अस्ति। अतः तस्य पालनाय अस्माभिः तपः आचरणीयम्। कारणं वयं तेषामेव वंशजाः, अस्माकं पुरतः अन्यः पर्यायः नास्ति। अतः अस्माभिः परिश्रमः करणीयः। सर्वे स्वजीवनाय किमपि कुर्वन्ति, किन्तु भारतीयानाम् आदर्शः सः न। भारतीयानाम् आदर्शः विश्वस्य कल्याणमेव। अतः आत्मविषये ये चिन्तयन्ति तेषां प्राबल्यं भारते नास्ति, ते आदर्शाः न सन्ति। यदा साम्प्रतमपि यः सर्वाधिकः धनिकः भारते निवसति, मुकेश अम्बानी, तस्य चित्रं कुत्रापि भारते कस्यामपि संस्थायां न दृश्यते। सः आदर्शः नास्ति।
विवेकानन्देन जीवने एकमपि पणं न अर्जितं, तस्य चित्राणि सर्वत्र दृश्यन्ते। कारणं यः तपम् आचरति, यः त्यागं करोति, तस्यैव पूजा भवति। यः केवलं स्वस्य निमित्तं जीवति, तस्य कोऽपि आदर्शं पुरतः न स्थापयति। अतः उन्नतं जीवनम् एतस्य व्याख्या का? तु मुकेश अंबानी न, विवेकानन्दः। अतः तादृशं जीवनं सर्वेषां भवेत् इति एव अस्माकं जीवने प्रयत्नः। तत् साधयितुमेव अस्माभिः यत्किमपि करणीयं तस्य निमित्तमेव करणीयमस्ति। अतः तपस्विनः यावत्पर्यन्तं वयं न भवामः, तावत्पर्यन्तं व्यक्तिगतजीवनस्य औन्नत्यं, सामूहिकजीवनस्य कल्याणम् उभयमपि साधयितुं न शक्ष्यामः। अतः अस्माकं पूर्वजैः यथा तपः आचरितः, तेनैव राष्ट्रस्य निर्माणं जातं। यथा अथर्ववेदे कश्चन मन्त्रः अस्ति, तत्र स्पष्टतया उक्तमस्ति, भद्रमिच्छन्त ऋषयः स्वर्विदः तपो दीक्षामुपासे दुरग्रे ततो राष्ट्रं बलमोजश्च जातं तदस्मै देवा उपसन्नमन्। भद्रमिच्छन्तः, सर्वेषां कल्याणं सुखम् इच्छन्तः ऋषयः, तैः दीक्षां स्वीकृत्य उपासना कृता, व्रतम् आचरितं, तेनैव राष्ट्रं निर्मितं, तस्य बलं निर्मितं, ओजः च निर्मितः। तैः ईश्वरत्वं प्राप्तुं साधना कृता, उपासना कृता, तेषामेव वयं वंशजाः। कारण वेदः एव अस्माकं जीवने आदर्शः। अतः अस्माभिः सः आदर्शः एव पुरतः संस्थापनीयः। समाजस्य कल्याणम् इति सामान्यं लक्ष्यं नास्ति, एकेन साधयितुं न शक्यते। अतः अस्माभिः अन्ये अपि भवेयुः। अतः अन्येषाम् आनयनं, ते अपि अस्मिन् कर्मणि योजिताः भवेयुः इति अस्माकं स्वाभाविकं कार्यं। तदा एव लक्ष्यं प्रति वयम् अग्रे सरामः। अतः अस्माकं प्रयत्नः प्रतिदिनं कः भवेत्? तु व्यापकः सम्पर्कः। ये केऽपि हिन्दवः निवसन्ति, तैः सह परिचयः इति प्रथमं कार्यं। परिचयः दृढः भवेत्, बन्धः सुदृढः भवेत् इति प्रयत्नः। अस्माकं द्वारा ते संस्कृतं प्रति आगच्छेयुः। कारणम् अस्माकं औन्नत्येः साधनमस्ति संस्कृतं। संस्कृतं, संस्कारः, संस्कृतिः, त्रयाणां शब्दानां परस्परावलम्बं लम्बितम् अस्ति। कारणं तत्र उपसर्गः अपि समानः, धातुः अपि समानः, केवलं प्रत्ययः भिन्नः। अतः यावत्पर्यन्तं संस्कृतं नागच्छति तावत्पर्यन्तं संस्काराः अपि न भवन्ति। संस्काराः न भवन्ति, अतः संस्कृतिः अपि दृढः न भवति। संस्काराः यदा दृढः भवन्ति तदा आचरणे आगच्छन्ति, तस्य नाम संस्कृतिः। यथा कोऽपि बुभुक्षितः अस्ति, भोजनं पुरतः अस्ति, सः भोजनं करिष्यति,
तस्य नाम प्रकृतिः। यदि बुभुक्षा अस्ति, भोजनं नास्ति, भोजनं क्रेतुमपि कोशे धनं नास्ति, सः बलात् कस्यापि भोजनं स्वीकृत्य खादति, तस्य नाम विकृतिः। यदि भोजनम् अस्ति, बुभुक्षा अपि अस्ति, कश्चन अतिथिः अकस्मात् अवतरति, तस्मै भोजयित्वा अवशिष्टं चेत् यजमानः खादति अथवा स्वयं बुभुक्षितः निद्राति, तस्य नाम संस्कृतिः। अतः अतिथि देवो भव इति संस्कारः वेदे उपनिषदि उक्तः। तस्य पालनं यः करोति सः सुसंस्कृतः। अतः संस्कारः पूर्वं जातः, व्यवहारे आगतः, अतः तस्य नाम संस्कृतिः। तो वयं भारतीय संस्कृतिः आचरामः, पूर्वं वयम् आचरामः, तदा अन्येभ्यः पाठयितुं शक्ष्यामः। अतः अस्माकं गणे ये केऽपि परिचिताः सन्ति ते आदौ संस्कृतं पठेयुः, तेन तेषामपि जीवने संस्काराः भविष्यन्ति। मिलित्वा सर्वेषाम् आचरणं समानं भविष्यति, तदा समूहस्य संस्कृतिः समाना इति वयं वदामः। तस्याः संस्कृत्याः प्रभावः आविश्वं भवेत् इति एव अस्माकं कामना। अतः समूहः अस्माभिः रचनीयः। तस्य निमित्तं समयः अनिवार्यः। अतः अस्माकं सञ्चालकः कः भवति अथवा संयोजकः, यः सर्वाधिकं समयं ददाति, यः सर्वान् एकत्रितं कर्तुं शक्नोति, एकत्रितं कर्तुं तेन स्वस्य अहङ्कारस्य तर्पणं करणीयं, तदा एव जनाः समीपम् आगच्छन्ति, अन्यथा दूरे एव तिष्ठति। अतः सः समयं दद्यात्, किन्तु अहं समयदानी अस्मि एतस्य अहङ्कारः अपि तस्य मा भवतु। तस्य भाषा कीदृशी इति महत्वपूर्णः विषयः नास्ति। सः समयं ददाति, सर्वान् एकत्रितं करोति। एकत्रितं किमर्थं करणीयं? तु ते सर्वे कार्ये योजनीयाः। अतः सः योजकः अपि भवेत्। योजकः इत्यस्य अर्थः, येपि केपि तस्य सविधे जनाः सन्ति, प्रत्येकस्य गुणाः के, दोषाः के इति सः जानाति। कारणं सर्वेषां जीवनं सः पूर्णतया जानाति। तस्य गृहस्थितिः, तस्य मनस्थितिः, तस्य चिन्तनम् इत्यादि सर्वं सः जानाति इति कारणेन कस्मिन् कर्मणि सः योजनीयः इति सः निर्णयं कर्तुं शक्नोति। योजिताः जनाः यदि प्रथमवारमेव असफलाः भविष्यन्ति कार्ये, तर्हि अग्रे कदापि ते कार्यं कर्तुं न उत्सहन्ते। अतः ते प्रथमवारं योजिताः चेत् यः योजकः, संयोजकः, तस्यैव दायित्वं ते सफलाः भवेयुः। अतः तेन परिश्रमाः करणीयाः, ते सफलाः भवेयुः। अतः केवलं दायित्वं वितरितं, मम कार्यं समाप्तम् इति नास्ति। एकवारं सः सफलः भवति चेत् अग्रिमवारं पुनः भवान् किमपि वदति, तदा सः सहर्षं स्वीकरोति, अन्यथा भीतः भवति। अस्माभिः संयोजकेन सेनायां यथा युद्धपरिस्थितौ सेनानायकः अग्रे भवति सर्वदा,
तथा अस्माभिः करणीयं नास्ति। सेनायां तु करणीयम् अनिवार्यं भवति। यदा कार्गिल् युद्धं जातं पाकिस्तानीजनाः उपरि शिखरे उपविष्टाः आसन्, पर्वतशिखरे। भारतीयसैन्यम् अधस्तात् उपरि गच्छति स्म। रात्रौ गन्तव्यं कारणं दिने गच्छन्ति चेत् तत्र हिमः, अतः वृक्षाः इत्यादि मध्ये न भवन्ति। उपरि ये जनाः उपविष्टाः ते साक्षात् द्रष्टुं शक्नुवन्ति के आरोहणं कुर्वन्तः सन्ति। पुनः आरोहणार्थं केवलम् एकः एव मार्गः भवति, इत्युक्ते द्वौ मिलित्वा गन्तुं न शक्नुतः। एकस्य पृष्ठे एकः, तथैव गन्तव्यं। रात्रिकाले गन्तव्यं चेत् तत्र सुरङ्गाः स्थापिताः सन्ति, माइन्स्। अतः तस्य उपरि पादः भवति चेत् विस्फोटः भवति। यः कोऽपि अग्रणी भवति तस्य तु मरणं निश्चितम्। अनन्तरं ये पृष्ठे भवन्ति ते जागृताः भवन्ति, अत्र माइन्स् सन्ति इति। अतः कथम् उल्लङ्घनं कृत्वा गन्तव्यम् अग्रे ते चिन्तयन्ति। किन्तु यः पुरतः नेतृत्वं करोति स्म सः तु मृतः। अतः युद्धे यावत्पर्यन्तं सेनानायकाः अग्रे न भवन्ति स्म तावत्पर्यन्तं सैनिकाः न गच्छन्ति स्म। अतः तस्मिन् युद्धे अधिकारिणां क्षतिः अधिका जाता। अस्माकं कर्मणि विपरीता स्थितिः। अग्रे सर्वे सैनिकाः, पृष्ठे सेना। तेन पृष्ठपोषणं करणीयं सर्वेषां। ते सफलाः भवेयुः तत् प्रयत्नः करणीयः। पुनः श्रेयसी तस्य भागाः न, ये अग्रे तेषां भागः। तेन ते उत्साहं पुनः प्राप्नुवन्ति, पुनः अग्रे कार्यं कर्तुम् उत्साहन्ति। अतः नेता कथं भवेत्, तु सः सर्वेषां योजनां कृत्वा तेषां साफल्याय स्वयं परिश्रमं करोति, तादृशः। एतेन तस्य गणः वर्धमानः भवति। शनैः शनैः अस्माकं व्याप्तिः कथं वा विशाला भवेत् इति एव तेन प्रयत्नः करणीयः अस्ति। तस्यैव नाम सङ्घटनमस्ति। आदौ तस्य व्यक्तिगतसम्बन्धः, अनन्तरं कार्यक्रमेषु वर्गेषु भिन्नभिन्न कारणेन सः आगच्छति, तेन कारणेन अन्यैः सह तस्य परिचयः भवति। अन्ये अपि तेन सह सम्बन्धं संस्थापयन्ति। पूर्वं तु एकेन सह बन्धः आसीत्, अग्रे तु सर्वैः सह सम्बन्धः भवति। सङ्घटनेन सह तस्य परिचयः भवति। इतोपि अग्रे विचारेण सह बद्धः भवति। तदा बहुनां किं भवति, एकस्मात् स्थानात् अन्यस्थानं प्रति तस्य स्थानान्तरणं भवति केनापि कारणेन। अत्र तु ग्रुप् गणः, तत्र तु कार्यं कर्तुं तस्य उत्साहः, कारणं सर्वे परिचिताः आत्मीयाः, तत्र बन्धः। नूतनं स्थानं गच्छति चेत् तथा स्थितिः तु न भवति। तत्रापि तेन कार्यं करणीयं, कारणं सः कार्यकर्ता। कस्यामपि स्थितौ तेन कार्यस्य आरम्भः करणीयः। किन्तु एतावत् धैर्यं दृढत्वं तस्य कदा भवति, यदा सः विचारेण प्रेरितः। व्यक्तिद्वारा प्रेरणा, संघटनद्वारा प्रेरणा, विचारद्वारा प्रेरणा इति चरणत्रयं सौकर्येण स्मरणं भवति इति कारणेन अहं पदत्रयं वदामि। बुद्धं शरणं गच्छामि, संघं शरणं गच्छामि, धम्मं शरणं गच्छामि।
अतः यदि सः विचारेण सह बद्धः भविष्यति तदा आजीवनं कार्यं करिष्यति। तादृशः कार्यकर्तारः अस्मासु अपि सन्ति। ते कुत्रचित् प्राप्यन्ते अन्यत्र स्थाने इति नास्ति। अतः तेषां जीवनं दृष्ट्वा अन्ये प्रेरिताः भवन्ति। केवलं भाषणेन कोऽपि प्रेरणां न प्राप्नोति। अतः सङ्घटने ये कार्यरताः तेव तेषां नूतनस्य प्रेरणास्थानानि। अतः तादृशैः सह तस्य परिचयः कथं भवेत् इति प्रयत्नः संयोजकेन करणीयः। तो एते सर्वे मिलित्वा वयं दीर्घं लक्ष्यं प्राप्तुं शक्नुमः यदि यत्र वयं निवसामः तत्र स्थितेः परिवर्तनं जातं तर्हि। अहं यत्र वसामि तत्र यदि मया साफल्यं प्राप्तं तैः अन्यत्रापि अमेरिकादेशे अन्ये ये कार्यकर्तारः सन्ति ते अपि तथैव साफल्यं प्राप्नुवन्ति इति अस्माकं मनसि विश्वासः। सर्वे मिलित्वा अस्माकं प्रयत्नेन सम्पूर्णसमाजे परिवर्तनं वयम् आनेष्यामः। यदि अहं गृहे उपविश्य चिन्तयामि अहं तु एकाकी अस्मि, परिश्रमं करोमि, लक्ष्यं तु एतावत् विशालं, तो अन्ये अपि सन्ति, अहम् एकाकी कुत्र, तस्य अनुभवः भवेत्। अन्ये अपि सन्ति एतस्य। अतः वारं वारं तादृशाणां कार्यकर्तॄणां मेलनं भवति। यथा वर्षे वयम् एकवारम् अत्र मिलामः, परस्परं पश्यामः। भवान् स्वस्थाने तथैव कार्यं कुर्वन् अस्ति इति यदा मम अनुभवः भवति तदा मम धैर्यम् इतोपि दृढं भवति। अहम् एकाकी नास्मि। तादृशः भावः तेषां मनसि अपि भवेत् ये अस्माभिः सह कार्यकर्तारः सन्ति। अतः मेलनानि मध्ये मध्ये आवश्यकानि। एकं तु तेन सङ्घटनं दृढं भवति, द्वितीयम् उत्साहः भवति। अन्यान् दृष्ट्वा तस्य मनसि यदि किञ्चित् वा निराशा आगता अस्ति सा समाप्ता भवति। अतः एकत्रीकरणानि आवश्यकानि। तु प्रतिदिनं न प्रतिसप्ताहं वयं पाठयामः। अतः पठनं पाठनम् इति निरन्तरं भवति। किन्तु मध्ये मध्ये उत्सवाः भवन्ति चेत् ये प्रतिदिनं नागच्छन्ति ते अपि आगच्छेयुः इति प्रयत्नः भवति। अतः कार्यक्रमाणां लक्ष्यद्वयम्। एकं तु उत्साहवर्धनं, द्वितीयं नूतनानाम् आनयनं तेन व्याजेन। अतः कार्यक्रमाः अपि तादृशाः, कार्यक्रमाणां रचना अपि तादृशी। प्रयोजनं साधयितुं नूतनानाम् आनयनं, पुरातनानाम् उत्साहवर्धनम् इति मध्ये मध्ये भवति चेत् तेषां यदि किञ्चित् वा निराशा आगच्छति अथवा तदेव कार्यं निरन्तरं करणेन बोर् भवन्ति, तदा तत् समाप्तं भवति। अतः मध्ये मध्ये कार्यक्रमाः अपि आवश्यकाः। तु मेलनानि, कार्यक्रमाः एतस्यापि प्रयोजनम् अस्ति सङ्घटने। एतेन मार्गेण वयम् अस्माभिः यत्किमपि चिन्तितं तत् साधयितुं प्रयत्नः करणीयः अस्ति। तस्य निमित्तं समयदानम् अनिवार्यम् अस्ति। अत्र तु छात्राः अल्पाः, येषां शिक्षणं जातं, शिक्षणं प्रचलति, अन्ये तु सर्वे वृत्तिं कुर्वन्ति। किन्तु कियत्पर्यन्तं धनार्जनं करणीयं, मृत्युपर्यन्तं वा? अस्माकं समाजजीवनस्य केचन आधारभूताः सिद्धान्ताः सन्ति। तत्र चतुर्णाम् आश्रमाणाम् उल्लेखः अस्ति। अतः
पञ्चविंशतिवर्षपर्यन्तम् अध्ययनम्, इतोपि 25 वर्षं यावत् गृहस्थाश्रमः, इतोपि अग्रे गृहस्थाश्रमः न वानप्रस्थाश्रमः। एतस्य अर्थः वनं गन्तव्यम् इति नास्ति। तु गृहे भूत्वा गृहस्य सम्पूर्णं सञ्चालनं कुटुम्बप्रमुखरूपेण अस्माकं शिरसि आसीत्। तत्सर्वं ज्येष्ठपुत्राय समर्प्य वयं मुक्ताः भवामः चेत् समाजकार्यं कर्तुं समयः भविष्यति। तस्य निमित्तम् अस्माभिः सिद्धता करणीया। वानप्रस्थीकार्यकर्तॄणां संख्या यदि भविष्यति तर्हि समयदानं कर्तुं जनाः अधिकाः प्राप्यन्ते। तदा कुतः जनाः भवेयुः, कार्यकर्तारः भवेयुः इति सर्वदा अस्माकं पुरतः समस्या अस्ति। सा समस्या अपि समाप्ता भविष्यति अथवा न्यूना भविष्यति। अतः वानप्रस्थीकार्यकर्तारः आधिक्येन निर्मातव्याः। तेषां मनस्थितिः केवलं तेषां न, गृहजनानामपि मनस्थितिः। अतः गृहेषु अस्माकमपि सम्बन्धः भवेत्, गृहजनैः सह अपि वार्ता सर्वदा भवेत्। एतद् उत्तमं कार्यमस्ति इति ते अपि जानीयुः। केवलम् एते कुत्रापि गच्छन्ति, किमपि कुर्वन्ति, अस्मान् समयं नियच्छन्ति इति तेषां मनसि भवति चेत् प्रतिक्रिया भविष्यति। ते अपि अनुकूलाः भवेयुः। अतः संस्कृतकुटुम्बः भवेत्। एतत् सर्वं यदि वयं करिष्यामः तु अस्माकं यत् लक्ष्यम् अस्माकं पूर्वजैः अस्माकं निमित्तं प्रदत्तं तद् वयं साधयितुं शक्ष्यामः। सर्वे अग्रे सर्वदा प्रयत्नशीलाः तु सन्ति एव, अग्रे अपि भविष्यन्ति। आजीवनम् अस्माभिः एतदेव कार्यं करणीयमस्ति इति दृढम् उक्त्वा स्मृत्वा इतः वयं प्रस्थानं करिष्यामः। धन्यवादः।